ீ குருமகோ ஏகவிம்சதி பத்திர பூஜை விநாயகருக்கு இருபத்தி ஓரு வகை இலைகள் சமர்ப்பணம் செய்தல் ஓம் உமா புத்திராய நமக மாச்சி பத்திரம் சமர்ப்பையாமி ஓம் கேரம்பாய नमः प्रहदीपत्रं समर्पयामि ॐ लम्बोदराय नमः पिल्बपत्रं समर्पयामि ॐ विरथाननाय नमः दूर्वां समर्पयामि ॐ धूमकेतवे नमः ॐ दुर्दूरपत्रं समर्पयामि ॐ प्रहते नमः पथरीपत्रं समर्पयामि ॐ अबवर्कथाय नमः अपमार्गपत्रं समर्पयामि त्वयि माधुराय नमः तुलसीपत्रं समर्पयामि चिरन्तनाय नमः सूदपत्रं समर्पयामि ओं कबिलाय नमः करवीरपत्रं समर्पयामि ओं विष्णुस्तुताय नमग विष्णुक्रान्तपत्रं समर्पयामि ओं अमलाय नमग आमलकीपत्रं समर्पयामि वों महते नमः पत्रं समर्पयामि ॐ सिन्धुराय नमः सिन्थूरपत्रं समर्पयामि ॐ गजननाय नमः जादीपत्रं समर्पयामि ॐ गण्डकलन्मथाय नमः गण्डलीपत्रं समर्पयामि ॐ शङ्करिप्रियाय नमः शमीपत्रं समर्पयामि ॐ भृङ्गराजत्कठाय नमः ஜ பத்திரம் சமர்ப்பே ஓம் அர்ஜுன தந்தாய நமக அர்ஜுன பத்திரம் சமர்ப்பே அர்க்கம் சமர்ப்பேக்தாய நமக தாடிமே பத்ம் சமர்ப்பேகவி புஷ்ப பூஜை விநாயகருக்கு இருபத்தி ஒரு வகை புஷ்பங்கள் சமர்ப்பித்தல் ॐ पञ्चास्य गणपतये नमग पुन्नागपुष्पं समर्पयामि ॐ महागणपतये नमग मन्तारपुष्पं समर्पयामि ॐ धीरगणपतये नमः धाडिमेपुष्पं समर्पयामि ॐ विश्वक्सेन गणपतये नमग वकुलपुष्पं समर्पयामि ॐ आमोदगणपतये नमः अमृणालपुष्पं समर्पयामि ॐ प्रमदगणपतये नमः पाडलीपुष्पं समर्पयामि ॐ रुद्रगणपतये नमः त्रोणपुष्पं समर्पयामि विद्यागणपतये नमः दुर्दूरपुष्पं समर्पयामि ॐ तुरिदगणपतये नमः चम्पकपुष्पं समर्पयामि ॐ कामितार्थप्रदगणपतये नमः केतकी पुष्पं समर्पयामि ॐ सम्मोहगणपतये नमः माधवी पुष्पं समर्पयामि ॐ विष्णुगणपतये नमः सम्यागपुष्पं समर्पयामि ॐ ईशगणपतये नमः अर्कपुष्पं समर्पयामि ॐ गजास्य गणपतये नमग कल्हारपुष्पं समर्पयामि ॐ सर्वसिद्धिगणपतये नमः ॐ सेवन्दिका पुष्पं समर्पयामि ओं वीरगणपतये नमः पिल्व पुष्पं समर्पयामि गन्धर्पगणपतये नमग करवीरपुष्पं समर्पयामि ओं उच्चिष्टगणपतये नमग कुन्दपुष्पं समर्पयामि ओं ब्रह्मगणपतये नमः பாரிஜாத புஷ்பம் ஏக விம்சதி தூர்வாக யுக்ம பூஜா தூர்வா என்றால் அருகம்புல் யுக்மம் என்றால் இரண்டு என்று பொருள் எனவே இரண்டு இரண்டு அருகம்புல்லாக சமர்ப்பிக்க வேண்டும் இருபத்தி ஓரு அருகம்புல் சமர்ப்பித்தல் ॐ गणाधिपाय नमः दूर्वायुक्मं समर्पयामि ॐ पाशाङ्कुशतलाय नमः दूर्वायुक्मं समर्पयामि ॐ आहुवाहनाय नमः दूर्वायुक्मं समर्पयामि ॐ विनायकाय नमः दूर्वायुग्मं समर्पयामि ओं सर्वशित्यप्रधाय नमग दूर्वायुग्मं समर्पयामि ओं एकदन्ताय नमग दूर्वायुग्मं समर्पयामि ओं इभवक्त्राय नमः दूर्वायुग्मं समर्पयामि ॐ मूषिकवाकनाय नमः दूर्वायुग्मं समर्पयामि ॐ कुमारगुरुवे नमः दूर्वायुक्मं समर्पयामि ओं कपिलवर्णाय नमः दूर्वायुक्मं समर्पयामि ॐ ब्रह्मचारिणे नमः दूर्वायुक्मं समर्पयामि ॐ मोदहस्ताय नमः दूर्वायुक्मं समर्पयामि ॐ सुरश्रेष्ठाय नमः

दूर्वायुक्मं समर्पयामि ॐ सुप्रसन्तनाय नमः दूर्वायुक्मं समर्पयामि ॐ सुराक्रजाय नमः दूर्वायुक्मं समर्पयामि ॐ उमापुत्राय नमः दूर्वायुक्मं समर्पयामि ॐ स्कन्दप्रियाय नमः दूर्वायुक्मं समर्पयामि ಪಿಗ ವಿನಾಯಕರು ಅಷ್ಟೋತ್ತರ ಸತನಾಮಾವಳಿ ಕೂರವೋ